ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिं आधारं सर्वविद्यानां हयग्रीवं उपास्महे। अथ षष्टाध्यायस्य तृतीयः पादः अलुगुत्तरपदे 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 पञ्चम्यास्तोकादिभ्यः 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 ओजसहोम्भस्तमसस्तृतीयायाः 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 मनसस्संज्ञायाम् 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 आज्ञायिनि च आज्ञायिनि च आज्ञायिनि च आत्मनश्च पूरणे आत्मनश्च पूरणे आत्मनश्च पूरणे वैयाकरणाख्यायां चतुर्थ्याः वैयाकरणाख्यायां चतुर्थ्याः वैयाकरणाख्यायां चतुर्थ्याः परस्य च परस्य च परस्य च हलदन्तात् सप्तम्याः संज्ञायाम् हलदन्तात् सप्तम्याः संज्ञायाम् हलदन्तात् सप्तम्याः संज्ञायाम् कारणाम्नि च प्राचां हलादौ कारणाम्नि च प्राचां हलादौ कारणाम्नि च प्राचां हलादौ मध्याद्गुरौ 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 अमूर्धमस्तकात् स्वाङ्गादकामी अमूर्धमस्तकात् स्वाङ्गादकामी अमूर्धमस्तकात् स्वाङ्गादकामी बन्धे च विभाषा बन्धे च विभाषा बन्धे च विभाषा तत्पुरुषे कृतिबहुलं तत्पुरुषे कृतिबहुलं तत्पुरुषे कृतिबहुलं प्रावृच्छरत्कालदिवांजे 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 विभाषावर्षक्षरशरवरात् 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 घनकालतनेषु कालनाम्नः घनकालतनेषु कालनाम्नः घनकालतनेषु कालनाम्नः शयवासवासिष्वकालात् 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 नेन्सिद्धबध्नातिशुच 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 स्थे च भाषायां स्थे च भाषायां स्थे च भाषायां
षष्ठ्या आक्रोशीम षष्ठ्या आक्रोशीम षष्ठ्या आक्रोशीम पुत्रेण्यतरस्याम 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 ऋतो विद्यायोनिसंबन्धेभ्यः ऋतो विद्यायोनिसंबन्धेभ्यः ऋतो विद्यायोनिसंबन्धेभ्यः विभाषास्वसृपत्योः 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 आनङ्ऋतो द्वन्द्वे आनङ्ऋतो द्वन्द्वे आनङ्ऋतो द्वन्द्वे देवता द्वन्द्वे च देवता द्वन्द्वे च देवता द्वन्द्वे च ईदग्ने सोमवरुणयोः ईदग्ने सोमवरुणयोः ईदग्ने सोमवरुणयोः इद्वृद्धौ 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 दिवो द्यावाम् दिवो द्यावाम् दिवो द्यावाम् दिवसश्च पृथिव्याम् दिवसश्च पृथिव्याम् दिवसश्च पृथिव्याम् उषासोषसः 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 मातरपितरावुदीचाम् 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 पितरा मातरा च छन्दसि पितरा मातरा च छन्दसि पितरा मातरा च छन्दसि स्त्रियाः पुंवद्भाषितपुंस्कादनुसमानाधिकरणे स्त्रियामपूरणी प्रियादिषु स्त्रियाः पुंवद्भाषितपुंस्कादनुसमानाधिकरणे स्त्रियामपूरणी प्रियादिषु स्त्रियाः पुंवद्भाषितपुंस्कादनुसमानाधिकरणे स्त्रियामपूरणी प्रियादिषु तसिलादिष्वा कृत्वसुचः तसिलादिष्वा कृत्वसुचः तसिलादिष्वा कृत्वसुचः क्यङ्मानिनोश्च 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 न कोपधायाः न कोपधायाः न कोपधायाः संज्ञापूरण्योश्च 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 वृद्धिनिमित्तस्य च तद्धितस्यारक्तविकारे वृद्धिनिमित्तस्य च तद्धितस्यारक्तविकारे वृद्धिनिमित्तस्य च तद्धितस्यारक्तविकारे स्वाङ्गाचेतः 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 जातेश्च जातेश्च जातेश्च
पुंवत् कर्म धारय जातीय देशीयेषु पुंवत् कर्म धारय जातीय देशीयेषु पुंवत् कर्म धारय जातीय देशीयेषु घरूपकल्पचेलड्ब्रुवगोत्रमतः तेषु न्योनी काचो ह्रस्वः घरूपकल्पचेलड्ब्रुवगोत्रमतः तेषु न्योनी काचो ह्रस्वः घरूपकल्पचेलड्ब्रुवगोत्रमतः तेषु न्योनी काचो ह्रस्वः नद्याशेषस्यान्यतरस्याम् उगितश्च आन्महतः समानाधिकरणजातीययोः आन्महतः समानाधिकरणजातीययोः आन्महतः समानाधिकरणजातीययोः द्व्यष्टनसंख्यायाम बहुव्रीह्यशीत्योः द्व्यष्टनसंख्यायाम बहुव्रीह्यशीत्योः द्व्यष्टनसंख्यायाम बहुव्रीह्यशीत्योः त्रेस्त्रयः विभाषा चत्वारिंशत् प्रभृतौ सर्वेषाम् विभाषा चत्वारिंशत् प्रभृतौ सर्वेषाम् विभाषा चत्वारिंशत् प्रभृतौ सर्वेषाम् हृदयस्य हृल्लेखयदण्ड्लासेषु हृदयस्य हृल्लेखयदण्ड्लासेषु हृदयस्य हृल्लेखयदण्ड्लासेषु वाशोकस्यन्यरोगेषु पादस्य पादाज्यातिगोपहतेषु पादस्य पादाज्यातिगोपहतेषु पादस्य पादाज्यातिगोपहतेषु पद्यत्यतदर्थे हिमकाशिहतिशुच ऋचर्षे वाघोषमिश्रशब्देषु उदकस्योदसंज्ञायाम् पेशं वासवाहनधिषु च एकहलादौ पूरयितव्येऽन्यतरस्याम् एकहलादौ पूरयितव्येऽन्यतरस्याम् मन्थौ धनसक्तु बिन्दुवज्रभारहारवीवधगाहेषु च
मन्थौ धनसक्तु बिन्दुवज्रभारहारवीवधगाहेषु च मन्थौ धनसक्तु बिन्दुवज्रभारहारवीवधगाहेषु च इको ह्रस्वो ज्ञो गालवस्य इको ह्रस्वो ज्ञो गालवस्य इको ह्रस्वो ज्ञो गालवस्य एकतद्धिते च एकतद्धिते च एकतद्धिते च ज्ञापो संज्ञा छन्दसोर्बहुलम् ज्ञापो संज्ञा छन्दसोर्बहुलम् ज्ञापो संज्ञा छन्दसोर्बहुलम् त्वे च त्वे च त्वे च इष्टकेशी कामालानां चिततूलभारिषु इष्टकेशी कामालानां चिततूलभारिषु इष्टकेशी कामालानां चिततूलभारिषु खित्यनव्ययस्य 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 अरुर्द्विषदजन्तस्य मुम् अरुर्द्विषदजन्तस्य मुम् अरुर्द्विषदजन्तस्य मुम् इच एकाचों प्रत्ययवच्च इच एकाचों प्रत्ययवच्च इच एकाचों प्रत्ययवच्च वाचं यमपुरन्दरौ च वाचं यमपुरन्दरौ च वाचं यमपुरन्दरौ च कारे सत्यागदस्य कारे सत्यागदस्य कारे सत्यागदस्य श्येन तिलस्य पाते ज्ञेम् श्येन तिलस्य पाते ज्ञेम् श्येन तिलस्य पाते ज्ञेम् रात्रेः कृतिविभाषाम् रात्रेः कृतिविभाषाम् रात्रेः कृतिविभाषाम् न लोपो न ज्ञः न लोपो न ज्ञः न लोपो न ज्ञः तस्मान्नुडचीं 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 न भ्रान्नपान्न वेदानासत्यानमुचिनकुलनखनपुंसकनक्षत्रनक्रनाकेषु प्रकृत्याम् न भ्रान्नपान्न वेदानासत्यानमुचिनकुलनखनपुंसकनक्षत्रनक्रनाकेषु प्रकृत्याम् न भ्रान्नपान्न वेदानासत्यानमुचिनकुलनखनपुंसकनक्षत्रनक्रनाकेषु प्रकृत्याम् एकादिश्चैकस्य चादुक् एकादिश्चैकस्य चादुक् एकादिश्चैकस्य चादुक् न गोप्राणिष्वन्यतरस्याम् न गोप्राणिष्वन्यतरस्याम् न गोप्राणिष्वन्यतरस्याम् सहस्य सस्संज्ञायाम् सहस्य सस्संज्ञायाम् सहस्य सस्संज्ञायाम् ग्रन्थान्ताधिके च ग्रन्थान्ताधिके च ग्रन्थान्ताधिके च
द्वितीये चानुपाख्ये, द्वितीये चानुपाख्ये, द्वितीये चानुपाख्ये, अव्ययी भावे च काले, अव्ययी भावे च काले, अव्ययी भावे च काले, वोपसर्जनस्य, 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 प्रकृत्याशिषी, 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 समानस्य छन्दस्य मूर्धप्रवृत्त्युदर्केषु, समानस्य छन्दस्य मूर्धप्रभृत्युदर्केषु, समानस्य छन्दस्य मूर्धप्रभृत्युदर्केषु, ज्योतिर्जनपदरात्रिनाभिनामगोत्ररूपस्थानवर्णवयोवचनबन्धुषु, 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 चरणे ब्रह्मचारिणी, चरणे ब्रह्मचारिणी, चरणे ब्रह्मचारिणी, तीर्थेये, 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 विभाषोदरे, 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 दृग्दृशवतुषु, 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 इदं किमोरीष्किम्, इदं किमोरीष्किम्, इदं किमोरीष्किम्, आसर्वनाम्नः, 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 विश्वग्देवयोश्चटेरद्र्यञ्चतावप्रत्यये, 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 समसमी, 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 तिरसस्तिर्यलोपे, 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 सहस्यसद्भिः, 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 सधमाधस्थयोश्छन्दसि, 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 द्व्यन्तरुपसर्गेभ्योपयीत्, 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 ऊदनोर्देशे, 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 अषष्ठ्यतृतीयास्थस्यान्यस्य दुगाशीराशास्थास्तितोत्सुकोतिकारकरागच्छेषु, अषष्ठ्यतृतीयास्थस्यान्यस्य दुगाशीराशास्थास्तितोत्सुकोतिकारकरागच्छेषु, अषष्ठ्यतृतीयास्थस्यान्यस्य दुगाशीराशास्थास्तितोत्सुकोतिकारकरागच्छेषु,
अर्थे विभाषा अर्थे विभाषा अर्थे विभाषा कोह कत्तत्पुरुषेचीं कोह कत्तत्पुरुषेचीं कोह कत्तत्पुरुषेचीं रथवदयोश्च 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 त्रिणे च जातौ त्रिणे च जातौ त्रिणे च जातौ कापथ्यक्षयोः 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 ईषदर्थे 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 विभाषापुरुषे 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 कवं चोष्णे कवं चोष्णे कवं चोष्णे पथिच्छन्दसि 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 पृषोदरादीनि यथोपदिष्टम् पृषोदरादीनि यथोपदिष्टम् पृषोदरादीनि यथोपदिष्टम् संख्याविसाय पूर्वस्यान्हस्याहनन्यतरस्याम्नो संख्याविसाय पूर्वस्यान्हस्याहनन्यतरस्याम्नो संख्याविसाय पूर्वस्यान्हस्याहनन्यतरस्याम्नो ढ्रलोपे पूर्वस्य दीर्घो णः ढ्रलोपे पूर्वस्य दीर्घो णः ढ्रलोपे पूर्वस्य दीर्घो णः सहि वहोरोदवर्णस्य सहि वहोरोदवर्णस्य सहि वहोरोदवर्णस्य साढ्यै साढ्वा साढ्येति निगमे साढ्यै साढ्वा साढ्येति निगमे साढ्यै साढ्वा साढ्येति निगमे संहितायां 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 कर्णे लक्षणस्याविष्टाष्टपञ्चमणिभिन्नच्छिन्नच्छिद्रस्रुवस्वस्तिकस्य कर्णे लक्षणस्याविष्टाष्टपञ्चमणिभिन्नच्छिन्नच्छिद्रस्रुवस्वस्तिकस्य कर्णे लक्षणस्याविष्टाष्टपञ्चमणिभिन्नच्छिन्नच्छिद्रस्रुवस्वस्तिकस्य न हि वृतिवृषि व्यधिरुचिसहितनिषुक्वौ न हि वृतिवृषि व्यधिरुचिसहितनिषुक्वौ न हि वृतिवृषि व्यधिरुचिसहितनिषुक्वौ वनगिर्योः संज्ञायां कोटर किं शुलकादीनां वनगिर्योः संज्ञायां कोटर किं शुलकादीनां वनगिर्योः संज्ञायां कोटर किं शुलकादीनां वले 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 मतौ बह्वचो नजिरादीनां मतौ बह्वचो नजिरादीनां मतौ बह्वचो नजिरादीनां शरादीनां च शरादीनां च शरादीनां च
इको वहे पीलोहो इको वहे पीलोहो इको वहे पीलोहो उपसर्गस्य घन्यमनुष्ये बहुलम् उपसर्गस्य घन्यमनुष्ये बहुलम् उपसर्गस्य घन्यमनुष्ये बहुलम् इकः काशे दस्तीं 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 अष्टनसंयायाम् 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 छन्दसि च छन्दसि च छन्दसि च चितेः कपीं चितेः कपीं विश्वस्य वसुराटोः विश्वस्य वसुराटोः विश्वस्य वसुराटोः नरे संयायाम् नरे संयायाम् नरे संयायाम् मित्रे चर्षौ मित्रे चर्षौ मित्रे चर्षौ मन्त्रे सोमाश्वेन्द्रियविश्वदेव्यस्य मतौ मन्त्रे सोमाश्वेन्द्रियविश्वदेव्यस्य मतौ मन्त्रे सोमाश्वेन्द्रियविश्वदेव्यस्य मतौ ओषधेश्च विभक्तावप्रथमायाम् ओषधेश्च विभक्तावप्रथमायाम् ओषधेश्च विभक्तावप्रथमायाम् रुचितनुघमक्षुतङ्कुत्रोरुष्याणाम् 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 इकसुङ्गीम् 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 द्व्यचोतस्तिङ्गः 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 निपातस्य च निपातस्य च निपातस्य च अन्येषामपि दृश्यते अन्येषामपि दृश्यते अन्येषामपि दृश्यते चौ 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 सम्प्रसारणस्य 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 इति अष्टाध्यायी सूत्रपाठे षष्ठाध्यायस्य तृतीयः पादः ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे